सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम प्रथमं भारतीनामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगती ख्यातम् षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तम् अष्टमं ब्रह्मचारिणी नवमं बुद्धिधात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती इति श्रीसरस्वती द्वादशनामस्तोत्रम्